तसीभूत समस्त देववनितां लोकैकदीपाङ्कुरां श्रीमन्मञ्जगडाक्षरप्तविभव ब्रह्मेन्द्रगङ्गाधरां वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सर्वमङ्गलमाङ्गल्ये शिवे त्र्यम्बके देवी नारायणी नमोऽस्तुते श्री महालक्ष्मी नमः ओं दीपायै नमः ओं दीपज्योत्यै नमः ओं दीपाङ्गत्वायै नमः दीपलक्ष्यायै नमः ओं दीपलक्ष्मी नमः ओं महालक्ष्मी नमः अनुग्रम्बायै नमः ओं महादेवायै नमः सदाशिवायै नमः ओं श्री महाज्योतिरूपायै नमः दीपज्योत्यै नमो नमः। भरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्यद्विरदमग्राद्या पारिषद्याः परःसदं विघ्नं निघ्नन्ति सततं विश्वक्षेणं तमाश्रये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदेन्द्रियं स्मरामि अयं मुहूर्तदा शुभमुहूर्तदा सिद्धिरस्तु यत्र योगीश्वर कृष्णो यत्र भारतो धनुर्धरः तत्र श्रीविजयो भूतिर्धर्मानिर्धर्मनिर्मम श्री गोविन्द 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 श्री महाविष्णुराज्ञेय प्रवर्तमानस्य अस्य ब्रह्मणः द्वितीयवरात्रे श्री स्वेदावराहकल्पे वैवस्वतामन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोचकाब्दे दक्षिणे पार्श्वे श्रीरङ्गस्य उत्तरदिक्प्रदेशे गङ्गाकावेर्यो मध्यदेशे अस्मिन् वर्तमानः व्यावहारिक चन्द्रमानेन प्रभवादि षष्ठी संवत्सराणां मध्ये सुभद्रनाम संवत्सरे दक्षिणायने वर्षऋतु जन्यमासे कृष्णपक्षे पंचम्यां तिथौ श्रीमान् श्रीमती गोत्रोगोस्य उलिपाल गोत्रोगोस्य लोकेश्वर रेड्डी नामधेयस्य कृष्णवेणी नाम्नेः कीर्तिका नाम्नेः दीक्षित नामधेयस्य सगकुटुम्बानां ओम युवासुवासा परिवीताकान् समुष्टेयान् अवधिजायमानः सन्दीरागर्भन्दतीरे रूपास्तान आवस्वद्भुस्यो नाभवन्तु श्रीमहागणाधिपूजयां पूजां समर्पयामि ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा भानस्पन्नोति विश्रीदसादनं श्री महागणाधिपतये नमः। यायामि अवाहयामि आसनं समर्पयामि। पूजयामि ओम गणानां
गणपतिं हवामहे कविं कवीनां कवस्त्रमस्त्रमं ज्येष्ठराजं ब्रह्मणस्पद आनस्तुन्नोतिविश्रीदसादनं श्रीमहागणाधिपतये नमः। अवाहयामि स्थापयामि पूजयामि ओं पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि आचमनीयं समर्पयामि उपचारिकेन स्नानं समर्पयामि अवोहिष्टावयोपस्थानभूते ददातन महेरणाय दक्षसे एवस्यवदमोरधस्तस्य वाजयते अनः शतीरिव मातरः तस्मा अरङ्गमामभोयस्य क्षया जतिन्वद आपो जनयदासनः श्रीमहागणाधिपतये नमः। वस्त्रयुक्ताम् अक्षतां समर्पयामि उदौण्ड्राम् अक्षतां समर्पयामि अन्दाम् अक्षतां समर्पयामि कुङ्कुमचूर्णाम् अक्षतां समर्पयामि यज्ञोपवीताम् अक्षतां समर्पयामि ओम आजनेदे परायदे दूर्वारन्तु विष्णुः दुहास्य समुद्रक्षं गृहायि मे पुष्पैः पूजयामि ओम उद्दानं दिवो हरतिं प्रतिव्यावैः स्मरणमुदाय धातमस्किं कविं सम्प्राण आसन्नो पात्रं जनयन्त देवाः माग्रावयामि सुवानुदानं सुतमस्तमस्तमं ज्येष्ठराजं ब्रह्मणास्पदानस्तुन्नोतिविश्रीदसादनं जगदन्दाय विद्महे वक्रतुण्डाय धीमहि तन्नो नन्दी प्रचोदयात्। गोविंदा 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 ओम शिवशां ओम भूः ओम भुवः ओम स्वः ओम महा ओम जनः ओम सत्यं सत्योर्वरेण्यं भर्गो देवस्य धीमहि यो नः प्रचोदयात्। आवाहयामि कलशदेवताभ्यो आवाहयामि स्थापयामि पूजयामि प्रणाम स्वागत प्रतिमा सन्निधि सन्निरोध सामुख्यमुद्धां प्रदर्श्य सुदर्शनाय नमः। आकलशे आवाहयामि ओम पादयोः प्रणाम स्वागत प्रतिमा सन्निधि सन्निरोध सामुख्यमुद्धां प्रदर्श्य ओम ब्रह्मादार शक्ते नमः गुणमगालाग्ने नमः ओम अनन्ताय नमः ओम धर्माय नमः ज्ञानाख्याय नमः ओम वैराग्याय नमः ओम श्री अस्मिन् कलशे श्रीमहासुदर्शनाय नमः। सुदर्शनमावाहयामि ओम पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि आचमनीयं समर्पयामि उपचारिकेन स्नानं समर्पयामि ओम अवोहिष्टामयोपस्थानभूते ददातन महेरणाय दक्षसे योगस्यवदमोरशस्तस्य बाधयते हरः सतीरिव मातरः तस्मा अरङ्गामभोयस्य क्षया जतिन्वत आपो जनयदासनः श्रीमहासुदर्शनाय नमः। वस्त्रां समर्पयामि ओम यज्ञोपवीतं अक्षतां समर्पयामि ओम अन्नां अक्षतां समर्पयामि ओम कुङ्कुमचूर्णाम् अक्षतां समर्पयामि श्रीमहासुदर्शनाय नमः। ओम सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नश्चक्र प्रचोदयात्। गरुणाय नमः वरुणदेवताभ्यो नमः ओम शिव्यावादनं च करिष्ये मात्यवां प्रवक्ष्य ओम प्राक्ष्यां ओम सुदर्शनाय नमः। ओम पादे नमः ओम चन्द्रावदनाय नमः चन्द्राणि नमः ओम चन्द्रसकोदरिये नमः चतुर्भुजाय नमः ओम चन्द्ररूपाय नमः इंदिराय नमः ओम इंदुशीतलाय नमः आज्ञादजनन्ये नमः ओम पुष्पे नमः ओम शिवाय नमः शिवगर्ये नमः ओम भास्कर्ये नमः ओम बिल्वनिलयाय नमः परारोहं हेममालिन्ये नमः ओम धनधान्यगर्ये नमः स्थैर्यसौम्याय नमः ओम शुभप्रदाय नमः सर्ववेश महानंदाय नमः ओम वरदक्षिणे नमः वसुप्रदाय नमः ओम सुभाय नमः ओम हिरण्यप्राकाराय नमः समुद्रतनयाय नमः ओम जयाय नमः मंगलाय नमः ओम विष्णुभक्तस्थलस्थिलाय नमः ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह
तां ममावह जातवेदो लक्ष्मीमनदकामिनी यस्यां हिरण्यं विन्देयं कावस्वं पुरुषानहम् अस्मभूर्वां प्रदमध्याम् अस्मिनादप्रबोधिनीं श्रियं देवीमुपक्वये स्वीर्मा देवीनु सदा तां सोऽस्मिनां हिरण्यप्रादानामात्रां ज्वलन्तीं तृप्तां तत्पयन्तीं मध्ये स्थितार्थेऽस्मिन् कीर्तिमर्पिन् ददातु मे शुद्धिवासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अबूदिमसमृत्यन्त सर्वान् निर्नुत मे गृहान् कुटुम्बानां क्षेमस्थैर्य धैर्यवीर्यविजयमया आयुरारोग्य अष्टैश्वर्याणामपि वृद्ध्यर्थं धर्माख्य काम्यमोक्ष सर्वसत्याख्य नमः श्रीमहालक्ष्मी विजयदशमी दिवसेनां श्रीमहालक्ष्मी विग्रहाणां कलश आवाहनञ्च सम्पूर्णसमये आधारविन्दयोः अर्चनां च करिष्ये ॐ स्वस्तिये नमः ॐ जगन्नाथे नमः ओम प्रगत्ये नमः ओम विगत्ये नमः ओम विद्याये नमः सर्वभूताय नमः ओम सुखे नमः परमात्मिकाय नमः ओम वाच्ये नमः ओम पद्मालयाय नमः पद्माये नमः ओम सुखे नमः ओम स्वाहाय नमः सुदाये नमः ओम सुदाये नमः ओम विद्याये नमः हिरण्मये नमः ओम लक्ष्मी नमः ओम महालक्ष्मी नमः ओम नारिकेल गुडकट्ट महानैवेद्यं निवेदयामि प्रोक्ष्य परिशिष्य शोषणदाहन प्लवनानि कृत्वा सुरविमुक्तयां प्रदर्श्य ओम प्रोक्ष्य परिशिष्य शोषणदाहन प्लवनानि कृत्वा सुरविमुक्तयां प्रदर्श्य महालक्ष्मी प्राणाय स्वाहा मानाय स्वाहा ज्ञानाय स्वाहा दानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा नारिकेलफलं निवेदयामि ओम राजाधिराजाय प्रसन्नसायिने नमो वयं वै श्रवणाय कुर्महे श्रे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम लक्ष्मी क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं काशीभूतसमस्तदेववनितां लौकैकदीपाङ्कुरां श्रीमन्मन्थगणाक्षरक्तविभव ब्रह्मेन्द्रगङ्गाधरां वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रियकान्ताय कल्याणनिधये निधयेत्तिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् गोविन्दा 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 सहस्रारसिगादिदीपनं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये इच्छाश्रवणात् श्रवणात् सुराणां चिदांसि निर्मुक्तभयानि सत्यः भवन्ति शैत्यास निवानदर्शि सार्गं सदाहं शरणं प्रपद्ये सङ्गेश विज्ञप्तिकरामयस्य चकारचक्रे चनुतिं निवर्तयेत् समाश्रियेऽहं वरपूरणीं यः सम्पूर्णनारायणनामकं मुनिम् ॐ भजं भगवान् श्रीमदखिलमहीमण्डलमण्डलधरणीधरमण्डलागण्डलस्य निखिलसुरासुरवन्दितवराहच्चेत्र शेषाचल गरुडाचल सिंहाचल वृषभाचल नारायणाचल अञ्जनाचल अनिशिगरिमाला कुलस्य
నాదముగబోధ నిధి బీది గుణసా భరణ సత్వ నిధి దత్వ నిధి భక్తి గుణపూర్ణ శ్రీశైల పూర్ణ గుణవ సంపరమ పరమ పురుష కృపా కోర విప్రవదంగ శృంగ గల గల గంగా సమాలింగితస్య శ్రీవక్షస్య మాయుష్య మారోద్యమాభిధా శుభమానం మహీయతే ధాన్యం ధనం వసుం బహుపుత్రలాభం సదసంవత్సరం దీర్ఘమాయుః శతమానం భవతి సదాయః పురుషస్య వేంద్రియే ఆయుష్యేవేంద్రియే ప్రతిష్ఠతి చేదశమి దినసే శ్రీ మహాలక్ష్మి పరిపూర్ణ కృపా కటాక్ష అనుగ్రహ ప్రసాద బల సిద్ధిరస్తు. పురుష ఏవేదకం సర్వం యద్భూతం యచ్చ భవ్యం ముఠామృతత్వశేషాణః యదన్నేనాదిరోహతి కేదావానస్య మహిమా అధోధ్యాయాగుష్టపూరుషः మాధోస్య విశ్వాభూతాని త్రిపాదస్యామృతం త్రిపాదోన్యముదై పురుషः మాధోస్యేవా భవాతి పునః అదో విశ్వం విక్రామతో ఆసనానసనే అపి తస్మాత్ విరాడ జాయత విరాజో అపి పురుషः సజాతో అత్యరిక్షదాం పద్భ్యాం భూమిమదో పురః యత్పురుషేణ హవిషా దేవాయజ్ఞమతన్వతాం వసంతో హస్యాచీరాజ్యం గ్రీష్మయుత్మసంజాతమజ్జసః येन सजातो अत्यरिक्षदां मध्यां भूमिमदो पुरः पुरुषेण हविषा देवायज्ञमतन्वता वसन्दोहस्यासन् परिदयः त्रिसप्तसविदकृताः देवायज्ञं तन्वानाः अवत्तं पुरुषं पशुं तैयज्ञं परेसि प्रोच्छन् पुरुषं जातमक्रदः येन देवा अयजन्ता साध्या ऋषयश्च येद् तस्मात् विराजदायत विराजते अभिपुरुषः सजातो अत्यरिक्षदां मध्या प्राणात् वायुरजायत नाभ्या आसीत् मध्यां भूमिमस्रो अहमेदं पुरुषं महान्तम् आदित्यवत्सस्तुभारे सर्वाणि रूपाणि विचित्रैः भवति नान्यः पन्दा विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यो आगवति यो देवानां पुरोहितः पूर्वं जनयन्तः देव अग्रे ततब्रवन् यद्दैवं ब्राह्मणो विद्यात् तस्य देवा असन्वते ॐ तस्योरापुरीमहे तातुं यज्ञाय तातुं यज्ञवदये ह्रीं शान्तिः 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 हिरण्यवर्णां हरिणीं सुवर्णरजस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मृतकामिनीं यस्यां हिरण्यं विन्देयं कावस्वं पुरुषानहम् अस्वपूर्वां प्रदां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे तस्य धाम वां तृणे आदित्यवर्णे तव सोऽपि नासोपनस्फुटे आर्द्रां यक्करिणीं यस्मिं सुवर्णां देवमालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावहां
तां ममावह जातवेदो लक्ष्मीमनदकामिनीं यस्यां हिरण्यं विन्देयं कावस्वं पुरुषाणहम् ॐ विष्णोर्नुगं वीर्याणि प्रवोचं यः पार्थिवानि इममेरयातुं शिरोहस्तभाजन्तरगुं सदस्तं मानस्तेजो विष्णो प्रराटमसि विष्णो पृष्ठमसि शिवैस्रवमसि विष्णवे त्वाम् दुरिताः यद्भूतं यच्छव्यम् इदन्नेनाधिरोहति यदावानस्य महिमा अधोऽध्यायागुश्च पूरुषः सत्यां भूमिमनो पुरः यद्मस्सरद्गविः संवानाः अवद्धं पुरुषं पशुं